ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः यद् ज्ञात्वा नेहभूयोऽन्यत् ज्ञातव्यमवशिष्यते ज्ञानं ते अहम् स इदं वक्ष्यामि अशेषतः यत् ज्ञात्वा न इह भूयः अन्यत् ज्ञातव्यं अवशिष्यते ज्ञानन्तेऽहं स विज्ञानम् ज्ञानन्तेऽहं स विज्ञानम् इदं वक्ष्याम्यशेषतः इदं वक्ष्याम्य शेषतः यज्ञात्वानेह भूयोन्यत् यज्ञात्वानेह भूयोन्यत् ज्ञातव्यमवशिष्यते ज्ञातव्यमवशिष्यते ज्ञानन्तेऽहं स विज्ञानमिदं वक्ष्याम्यशेषतः ज्ञानन्तेऽहं स विज्ञानमिदं वक्ष्याम्यशेषतः यज्ञात्वानेह न्यान भूयोऽन्यज्ञातव्यमवशिष्यते यज्ञात्वानेह भूयोऽन्यज्ञातव्यमवशिष्यते ज्ञानन्तेऽहं स विज्ञानमिदं वक्ष्याम्यशेषतः ज्ञानन्तेऽहं स विज्ञानमिदं वक्ष्याम्य शेषतः भूयोन्यज्ञातव्यमवशिष्यते मनुष्य